श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। भूषणैरुत्तमैर्हीनां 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 भर्तृवात्सल्यभूषणां भर्तृवात्सल्यभूषणां भूषणैरुत्तमैर्हीनां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां भर्तृवात्सल्यभूषणां राक्षसाधिपसंवृद्धां राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां बन्धुभिश्च विनाकृतां राक्षसाधिपसंवृद्धां राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां बन्धुभिश्च विनाकृतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां वियूथां सिंहसंवृद्धां वियूतां सिंहसंवृद्धां बद्धां गजवधूमिव बद्धां गजवधूमिव वियूथां सिंहसंवृद्धां वियूतां सिंहसंवृद्धां बद्धां गजवधूमिव बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां शारदाभ्रैरिवावृतां चन्द्ररेखां पयोदान्ते चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां शारदाभ्रैरिवावृतां वियूतां सिंहसंवृद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां क्लिष्टरूपाम् असंस्पर्शाद् क्लिष्टरूपाम् असंस्पर्शात् अयुक्तामिव वल्लकीम् अयुक्तामिव वल्लकीं क्लिष्टरूपाम् असंस्पर्शाद् क्लिष्टरूपाम् असंस्पर्शात् अयुक्तामिव वल्लकीम् अयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्तां सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसी वशे अयुक्तां राक्षसी वशे सीतां भर्तृवशे युक्तां सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसी वशे अयुक्तां राक्षसी वशे क्लिष्टरूपाम् असंस्पर्शात् अयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसी वशे अशोकवनिका मध्ये अशोकवनिका मध्ये शोकसागरमाप्लुतां शोकसागरमाप्लुताम् अशोकवनिका मध्ये अशोकवनिका मध्ये शोकसागरमाप्लुतां शोकसागरमाप्लुतां ताभिः परिवृतां तत्र ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं सग्रहामिव रोहिणीं ताभिः परिवृतां तत्र ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं सग्रहामिव रोहिणीम् अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं ददर्श हनुमान् देवीं लतामकुसुमामिव लतामकुसुमामिव ददर्श हनुमान् देवीं ददर्श हनुमान् देवीं लतामकुसुमामिव लतामकुसुमामिव सामलेन च दिग्धाङ्गी सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता वपुषा चाप्यलङ्कृता सामलेन च दिग्धाङ्गी सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता वपुषा चाप्यलङ्कृता ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणालीपङ्कदिग्धेव मृणालीपङ्कदिग्धेव विभाति न विभाति च विभाति न विभाति च मृणालीपङ्कदिग्धेव मृणालीपङ्कदिग्धेव विभाति न विभाति च विभाति न विभाति च
च मलिनेन च वस्त्रेण मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीम् परिक्लिष्टेन भामिनीम् मलिनेन च वस्त्रेण मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीम् परिक्लिष्टेन भामिनीम् मृणाली पङ्कतिग्देव विभाति न विभाति च मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीम् संवृतां मृगशाभाक्षीम् संवृतां मृगशाभाक्षीम् ददर्श हनुमान् कपिः ददर्श हनुमान् कपिः संवृतां मृगशाभाक्षीम् संवृतां मृगशाभाक्षीम् ददर्श हनुमान् कपिः ददर्श हनुमान् कपिः तां देवीं दीनवदनां तां देवीं दीनवदनाम् अदीना भर्तृतेजसा अदीनां भर्तृतेजसा तां देवीं दीनवदनां तां देवीं दीनवदनाम् अदीना भर्तृतेजसा अदीनां भर्तृतेजसा संवृतां मृगशाभाक्षीम् ददर्श हनुमान् कपिः तां देवीं दीनवदनाम् अदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन रक्षितां स्वेन शीलेन सीताम् असितलोचनां सीताम् असितलोचनाम् रक्षितां स्वेन शीलेन रक्षितां स्वेन शीलेन सीताम् असितलोचनां सीताम् असितलोचनाम् तां दृष्ट्वा हनुमान् सीतां तां दृष्ट्वा हनुमान् सीताम् मृगशाभनिभेक्षणां मृगशाभनिवेक्षणाम् तां दृष्ट्वा हनुमान् सीतां तां दृष्ट्वा हनुमान् सीताम् मृगशाभनिभेक्षणां मृगशाभनिवेक्षणाम् रक्षितां स्वेन शीलेन सीताम् असितलोचनाम् तां दृष्ट्वा हनुमान् सीताम् मृगशाभनिवेक्षणाम् मृगकन्यामिव त्रस्तां मृगकन्यामिव त्रस्ताम् वीक्षमाणां समन्ततः वीक्षमाणां समन्ततः मृगकन्यामिव त्रस्तां मृगकन्यामिव त्रस्ताम् वीक्षमाणां समन्ततः वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैः दहन्तीमिव निःश्वासैः वृक्षान् पल्लवधारिणः वृक्षान् पल्लवधारिणः दहन्तीमिव निःश्वासैः दहन्तीमिव निःश्वासैः वृक्षान् पल्लवधारिणः वृक्षान् पल्लवधारिणः मृगकन्यामिव त्रस्ताम् वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैः वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां शङ्कादमिव शोकानाम् दुःखस्योर्मिमिवोत्थितां दुःखस्योर्विमोचिताम् सङ्घातमिव शोकानां सङ्घातमिव शोकानाम् दुःखस्योर्मिमिवोत्थितां दुःखस्योर्विमोचिताम् तां क्षामां सुविभक्ताङ्गीं तां क्षामां सुविभक्ताङ्गीम् विनाभरणशोभिनीं विनाभरणशोभिनीम् तां क्षामां सुविभक्ताङ्गीं तां क्षामां सुविभक्ताङ्गीम् विनाभरणशोभिनीं विनाभरणशोभिनीम् सङ्घातमिव शोकानाम् दुःखस्योर्मिमिवोत्थिताम् तां क्षामां सुविभक्ताङ्गीम् विनाभरणशोभिनीम् प्रहर्षमतुलं लेभे प्रहर्षमधुलं लेपे मारुतिः प्रेक्ष्य मैथिलीं मारुतिः प्रेक्ष्य मैथिलीम् प्रहर्षमतुलं लेभे प्रहर्षमधुलं लेपे मारुतिः प्रेक्ष्य मैथिलीं मारुतिः प्रेक्ष्य मैथिलीम् हर्षजानी च सोश्रूणि हर्षजानी च सोश्रूणि तां दृष्ट्वा मदिरेक्षणां तां दृष्ट्वा मदिरेक्षणाम् हर्षजानि च सोश्रूणि हर्षजानि च सोश्रूणि तां दृष्ट्वा मदिरेक्षणां तां दृष्ट्वा मदिरेक्षणाम् प्रहर्षमधुलं लेभे मारुतिः प्रेक्ष्य मैथिलीम् हर्षजानि च सोश्रूणि
तां दृष्ट्वा मदिरेक्षणाम् मुमोच हनुमांस्तत्र मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमश्चक्रे च राघवम् मुमोच हनुमांस्तत्र मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् लक्ष्मणाय च वीर्यवान् नमस्कृत्वा स रामाय नमस्कृत्वा च रामाय लक्ष्मणाय च वीर्यवान् लक्ष्मणाय च वीर्यवान् सीता दर्शन संहृष्टः सीता दर्शन संहृष्टः हनुमान् संवृतोऽभवत् हनुमान् संवृतोऽभवत् सीता दर्शन संहृष्टः सीता दर्शन संहृष्टः हनुमान् संवृतोऽभवत् हनुमान् संवृतोऽभवत् मुमोच हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीता दर्शन संहृष्टः हनुमान् संवृतोऽभवत् इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे राक्षसी परिवारो नाम सप्तदश सर्गः जानकीकान्तस्मरणम् जय राम राम